इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। भाजपा दलस्य राष्ट्रिय कार्यकारिणी सम्मेलनम् अद्य नवदिल्ल्याम् आरभते। प्रधानमन्त्री श्रीमोदी ह्यः सिकन्दराबादतः विशाखापत्तनमिति मार्गसंयोजकं वन्दे भारत एक्सप्रेस रेलयानं हरितध्वज प्रदर्शन पुरस्सरं समारब्धवान्। निर्वाचनायोगेन अद्य दूरस्थ मतदान यन्त्रस्य प्रदर्शनाय तथा च तद्विषये चर्चार्थं सर्वदलीयोपवेशनम् आहूतमस्ति। नेपालस्य पश्चिमक्षेत्रे पोखरायां दुरापन्नायां विमान दुर्घटनायां 68 जनाः मृत्युमुपगताः। अपि च गतरात्रौ तिरुवनन्तपुरे भारतीय क्रिकेट दलेन श्रीलंकादलं 17-300 धावनांकैः पराजित्य श्रृंखला 3-0 इत्यन्तरालेन विजिता। अथवार्ताः विस्तरेण। भाजपा दलस्य राष्ट्रिय कार्यकारिणी सम्मेलनम् अद्य नवदिल्ल्याम् आरभते। द्विदिवसीयेऽस्मिन् सम्मेलने प्रधानमन्त्री नरेन्द्रमोदी, भाजपा दलस्य राष्ट्रियाध्यक्षः जगत्प्रकाशः नड्डाः, गृहमन्त्री अमितशाहः, केन्द्रीयमन्त्रिणः, भाजपा दलशासित राज्यानां मुख्यमन्त्रिणः, दलस्य अन्ये वरिष्ठनेतारः तथा सम्मिलिताः भविष्यन्ति। प्रधानमन्त्री मोदी श्वः सम्मेलनस्य समापन सत्रं सम्बोधयिष्यति। उपवेशनात् प्राक् अद्य प्रातः भाजपा दलस्य राष्ट्रिय कार्यालय पदाधिकारिणां एकं उपवेशनं भविष्यति। राष्ट्रिय कार्यकारिणी उपवेशनस्य प्रथमे दिवसे प्रधानमन्त्री नरेन्द्र मोदी मध्याहे पटेल चौक इत्येतस्मात् स्थलात् संसद मार्गस्थलं यावत् मार्ग प्रदर्शनं करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः प्रोक्तवान् यत् वन्दे भारत एक्सप्रेस इति रेलयानं नवभारतस्य क्षमतायाः प्रतीकभूतमस्ति, यद्धि तीव्रगत्या परिवर्तमाने देशे सहायकं सेत्स्यति। प्रधानमन्त्री श्रीमोदी सिकन्दराबादतः विशाखापट्टनम् इति मार्गसंयोजकं वन्दे भारत एक्सप्रेस रेलयानं हरितध्वज प्रदर्शन पुरस्सरं समारब्धवान्। अत्र कार्यक्रमे सः दृश्य श्रव्यतन्त्र माध्यमेन सहभागितां कृतवान्। प्रधानमन्त्रिणा उक्तं यत् अत्र मार्गे संचाल्यमानेन रेलसेवा सौविध्येन जीवनयापनं सरलं भविष्यति, पर्यटनक्षेत्रं सुदृढं भविष्यति, अर्थव्यवस्थायां चापि लाभः असंशयमेव भविष्यति। तेनोक्तं यत् वन्दे भारत एक्सप्रेस रेलयानं सांस्कृतरूपेण वैविध्यं भजमानयोः तेलंगाना आन्ध्रप्रदेश राज्ययोः परस्परं संयोजनं करिष्यति। प्रधानमन्त्रिणा उक्तं यत् गतेष् कतिपय वर्षेष् 7 वन्दे भारत रेलयानानि 23 लक्ष किलोमीटर मितस्य यात्रां विहितवन्ति, अथ च 40 लक्ष यात्रिणः यात्रां कृतवन्तः। रेलविभागस्य वित्तसंकलन पत्रमपि पूर्वापेक्षया विवर्ध्य 3000 कोटि रूप्यकाणि अभवत्। नेपालस्य पश्चिमक्षेत्रे पोखरायां येति एयरलाइन्स समवायस्य विमानं दुर्घटनाग्रस्तं सञ्जातम्, यत्र 68 जनाः मृत्युमुपगताः। विमानमिदं प्रातः 10 त्रिभुवन अन्ताराष्ट्रिय विमानपत्तनस्थलात् उड्डयनं समारब्धवत्। अथ रविवासरे प्रातः नेपाले वातावरणे प्रतिकूलत्वात् अतिवृष्टिकारणाच्च इयं दुर्घटना दुरापन्ना। विमानं कास्की जनपदस्य पोखरा विमानपत्तनस्थलात् 1.5 किलोमीटर मितं दूरे दुर्घटनाग्रस्तं जातम्। नेपालस्य प्रधानमन्त्री पुष्पकमल दहल प्रचण्डः एतां दुर्घटनाम् आलक्ष्य दुःखं प्रकटीकृतवान्। निर्वाचनायोगेन अद्य दूरस्थ मतदान यन्त्रस्य प्रदर्शनाय तथा च तद्विषये चर्चार्थं सर्वदलीयोपवेशनम् आहूतमस्ति। अस्यां संगोष्ठ्यां प्राविधिक विशेषज्ञ समितेः सदस्याः उपस्थिताः भविष्यन्ति। निर्वाचनायोगेन बहुक्षेत्रीय विद्युत मतदान यन्त्राणि उपयोक्तुं प्रवासिनां कृते दूरस्थ मतदान यन्त्राणां प्रस्तावः प्रदत्तः अस्ति। अनेन पदक्षेपेण सामाजिक परिवर्तनं सम्भाव्यते। क्रीडावार्तासु गतरात्रौ तिरुवनन्तपुरे भारत श्रीलंका दलयोः मध्ये तृतीय एकदिवसीय अन्ताराष्ट्रिय क्रिकेट स्पर्धायां भारतेन श्रीलंका दलं 17-300 धावनांकैः पराजित्य श्रृंखला 3-0 इत्यन्तरालेन विजिता। विराट कोहलिना सर्वाधिकाः धावनांकाः समर्जिताः। इति वार्ताः।